शंकर जय जय शंकर हर हर शंकर जय जय शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर उपातक्षिद्वारा श्री परमेश्वर प्रीत्यर्थम शुभेशोभने मुहूर्ते जम्बूद्वीपे भरतवर्षे भरतखंडे स्मृतमान व्यावहारिक चांद्रमाणेन श्रीमन्मुखसंवत्सरे दक्षिणायने श्रावणमासे शुक्लपक्षे अष्टम्यां वासरः सौम्यवासरे शुभनक्षत्रे शुभक्षेत्रे गंगा पूजनं करिष्ये। नमामि गंगे तव पादपङ्कजं सुरासुरैर्वन्दित दिव्यरूपं भुक्तिं च मुक्तिं च ददासि भावानुसारेण यथा नराणां गंगाम्बायै नमः ध्यायामि गंगाम्बायै नमः आवाहयामि गंगाम्बायै नमः आसनं समर्पयामि गंगाम्बायै नमः पाद्यं समर्पयामि गंगाम्बायै नमः अर्घ्यं समर्पयामि गंगाम्बायै नमः आसनं समर्पयामि गंगाम्बायै नमः वस्त्रं कैमरा पूजमानाः गंगाम्बायै नमः वस्त्रयुग्मं समर्पयामि गंगाम्बायै नमः हरिद्रा कुंकुमं समर्पयामि सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते। गंगाम्बायै नमः हरिद्रा कुंकुमाक्षतानि समर्पयामि सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते। गंगाम्बायै नमः हरिद्रा कुंकुमं समर्पयामि वाटर में ओम सर्वस्य देवस्य पत्यै नमः ओम ईशानस्य देवस्य पत्यै नमः ओम पुष्पते देवस्य पत्यै नमः ओम रुद्रस्य देवस्य पत्यै नमः ओम उग्रस्य देवस्य पत्यै नमः ओम भीमस्य देवस्य पत्यै नमः ओम महादेवस्य पत्यै नमः। गंगाम्बायै नमः नानाविध परिमलपत्र पुष्पाक्षतानि समर्पयामि नमामि गंगे तव पादपङ्कजं सुरासुरैर्वन्दित दिव्यरूपं भुक्तिं च मुक्तिं च ददासि नित्यं भावानुसारेण यथा नराणां गंगाम्बायै नमः पुष्पाञ्जलिं समर्पयामि गंगाम्बायै नमः धूपमाघ्रापयामि गंगाम्बायै नमः साक्षात् सवितृदीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यं ओम नमो भगवती अशेष तीर्थालवाले शिवजटाधिरूढे येहि गंगे गंगांबिके नमः स्वाहा गंगाम्बायै नमः पृथूक निवेदनं समर्पयामि गंगाम्बायै नमः पृथूक निवेदनं समर्पयामि गंगाम्बायै नमः पृथूक निवेदनं समर्पयामि। ओम वेदाहमेकं पुरुषं महान्तम् आदित्यवन्दनमस्तुवारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवनिदास्ते। गंगाम्बायै नमः नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव हर गंगे हर गंगे हर गंगे। गंगाध्यान पुरस्सरं गंगां प्रविश्य
गंगा गंगेति योद्रुयाद्यो जनानां शतैरपि उच्यते सर्वपापेभ्यो गच्छति विश्वेशं माधवं दण्डपानं च भैरवं वन्दे काशीं गुहां गंगां भवानीं मणिकर्णिकां स्नानकाले पठे नित्यं यत्र यत्र जलाशये गंगासारमाप्नोति प्रपठेनात्र संशयः गंगे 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 చెప్పండి ఇహ జన్మని అందరూ చెప్తారు జన్మని జన్మాంతర దోష నివారణార్థం బాల్య కౌమార వార్ధక్యేషు సర్వ దోష నివారణార్థం మాతృనింద గురునింద సర్వదోష నివారణార్థం మమ సర్వ దోష నివారణార్థం ఋషికేశు సన్నిధౌ వీరభద్ర క్షేత్రౌ గంగా స్నానం గురుచరణ సన్నిధౌ స్నానం కరిష్యామి. हर गंगे हर गंगे हर गंगे गंगे సర్వదోష నివారణార్థం సార్ దగ్గరికి వెళ్తే విజువల్ నన్ను కూడా తెలుసు. లేకుండా సన్యాసం జయ జయ శంకర జయ జయ శంకర హర హర శంకర హర హర శంకర జయ జయ శంకర హర హర శంకర జయ జయ శంకర హర హర శంకర జయ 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 శంకర హర హర శంకర జయ జయ శంకర హర హర శంకర జయ జయ శంకర హర హర శంకర జయ జయ శంకర జయ జయ శంకర హర హర శంకర హర హర శంకర జయ జయ శంకర జయ జయ శంకర హర హర శంకర హర హర శంకర జయ జయ ఆంధ్రదేశస్య ప్రత్యేక స్థాయి ప్రాప్త్యర్థం ఆదిత్యాది నవగ్రహ దోష పరిహారార్థం ఆదిత్యాది నవగ్రహ శాంతి హోమాక్షే కర్మ కరిష్యే ఆదో నిర్విఘ్నేన బ్రహ్మాగణాధిపతి పూజాం కరిష్యే ఓం గణానాం బ్రహ్మణస్పదాన్
गंगापतये नमः ध्यायामि गंगापतये नमः आवाहयामि गंगापतये नमः नवरत्नसिंहासनं समर्पयामि गंगापतये नमः पादयोः पाद्यं समर्पयामि गंगापतये नमः हस्तयोः अर्घ्यं समर्पयामि गंगापतये नमः मुखे आचमनीयं समर्पयामि गंगापतये नमः औपचारिकस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि गंगापतये नमः वस्त्रार्थं पुष्पं समर्पयामि गंगापतये नमः यज्ञोपवीतार्थं पुष्पं समर्पयामि गंगापतये नमः दिव्यश्री चन्दनं समर्पयामि गंगापतये नमः पुष्पाक्षतैः पूजयामि गं सुमुखाय नमः गं एकदन्ताय नमः गं कपिलाय नमः गं गजनन्दाय नमः गं नमोदराय नमः गं विकटाय नमः गं विघ्नराजाय नमः गं गणाधिपाय नमः गं धूमकेतवे नमः गं गणाध्यक्षाय नमः गं भालचन्द्राय नमः गं निरायणाय नमः गं सूर्यपुत्राय नमः गं सूर्यप्रसन्नाय नमः गं हेरम्बाय नमः गं स्कन्दपूर्वजाय नमः गं सर्वसिद्धिप्रदायकाय नमः श्रीमहागणाधिपतये नमः नानाविध परिमलपत्र पुष्पाक्षतान् समर्पयामि गंगणपतये नमः धूपमात्रापयामि गंगणपतये नमः साक्षात् देवं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नैवेद्यम् गंगणपतये नमः मोहस्यद्धन्ता अम्बूलं समर्पयामि ओम हिरण्यपात्रं आनन्दकर्पूरमङ्गल नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव सुमुखश्चेतदन्तस्य कपिलः गंगोदरस्य विकटविघ्नराजोगणाधिपः धूमकेतुर्गाध्यक्षपालिन्दोगजानः वक्रतुण्डस्य प्रकण्डहेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि पठे श्रेयादपि विद्यारम्भे वाहे सुकरेषु निर्गमेषु शृङ्गामे सर्वकार्येषु विघ्नस्तस्यर्गायते महागणाधिपतये नमः अनेक प्राप्तं नमस्काराञ्जलिं समर्पयामि अनया एव क्षतिद्यानावाहनाय षोडशोपचारपूजा च भगवान् सर्वात्मकः सर्वं श्री महागणपतये सुप्रीतः सुप्रसन्ना भवतु उत्तरे शुभकर्मण्य विघ्नमस्ति भवन्तो ब्रुवन्तु उत्तरे शुभकर्मण्य विघ्नमस्तु महागणपति प्रसादं शिरसा गृह्णामि सहस्रपरमा देवी श्रमोराघ्राङ्कुर सर्वगुंहरदेवां दूर्वादस्वप्ननाशिनी महागणपति प्रसाद सिद्धिरस्तु चक्षुषी नासिके श्रोत्रे हृदयमालभ्य दक्षिणोत्तरो पाणिं पादौ कृत्वा सपृष्टौ ओमिति प्रतिपद्यते ओम पूर्वं संकल्पित सकलाभीष्टफलसिद्धिम् आन्ध्रराष्ट्रस्य प्रत्येकस्थायी सम्प्राप्त्यर्थम् आदित्यादिनवग्रह शान्ति होमाक्षे कर्म करिष्ये यत्राग्निस्थाप्यते तत्र श्वेततन्दुरजो न्याया प्रादेशमार्गं चतुरस्रं सन्निलङ्गलभयित्वा वाभ्यां दर्भाभ्यां लक्ष्य प्रादेश पूर्वमदकं संदक्षिणारम्भमालिकेत् अथो देशे परस्सं स्तम्भस्यमारम्भमालिकेत् अवाकरोऽभ्युक्ष्या नैऋत्यान् देशे निरस्य अपवुपस्पृश्य